ऋक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ पयः पृथिव्यां पययोकदीपो पयो दिव्यन्तरिक्षे पयो दाः पयस्पतिः पदिशः सन्तु मयं मा विष्णोरैराट्मासे विष्णोः सनपतिरेस्तो विष्णो सूर्यसि विष्णो दूर्वसि वैष्णवमसि विष्णुर्वीत्वा अग्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता वसवो देवता रुद्रा देवता आदित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो। ॐ द्योः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्तिः श्रवगं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधिः सुशान्तिर्भवतु। सविदुरितानि पैरासुवा जनवधिरं तन्नया शुवा इमा रुद्राय तवसे कपरदिनी छयवैराय महिमते जतो शमसद्विपदे चतुष्पदे कृष्णं दं द्रामे तुरमा एतन्ते देवा सवितृयज्ञं राहुर्बृहस्पतये ब्रह्मणे तेन जज्ञमवतेन मयं नमः। ज्योतिर्जोखता माजस्य बृहस्पतिर्जज्ञमिमन्तनो त्वरिष्ठं जज्ञगुं समिमं ददातु विश्वे देवा संयमादय कामोर्प्रतिष्ठितः प्रतिष्ठा येन जगेन वयं येन मनुमेव अक्षितां भवतु। नान्ता गणपतिगं हवामहे प्रियाणान्त्वा प्रियपतिगं हवामहे निधीनान्त्वा निधिपतिगं हवामहे वशोर्ममयाहं शीघ्रबधमा नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो भ्रातेभ्यो भ्रातपतिभ्यश्च वो नमो नमः भ्यो बृहस्पतिभ्यश्च वो नमो नमः नूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः देवताभ्यो नमः ते नमः।